श्रीमद्भागवतमहापुराणं द्वितीयस्कन्धः अथ षष्ठोऽध्यायः विराट् पुरुषनिन् महिमै विळक्कम्। ब्रह्मोवाच वाचां वह्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोरोषधीनां च घ्राणो मोदप्रमोदयोः रूपाणां तेजसां चक्षुः दिवः सूर्यस्य चाक्षिणी कर्णौ दिशां च तीर्थानां श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तु साराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायोश्च सर्वमेधस्यश्चैव हि रोमान् युद्भिज्जजातीनां यैर्वा यज्ञस्तु संवृतः केशश्मश्रुनखान् यस्य शिलालोहाभ्रवीत्युतां बाहवो लोकपालानां प्रायशः क्षेमकर्मणां विक्रमो भूर्भुवस्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसशिष्ण उपस्थस्तु प्रजात्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निरृतेर्मृत्योर्निरयस्य गुतस्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाढ्यो नदनदीनां तु गोत्राणाम् अस्ति संहतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पदं धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव तैमे मुनयोऽग्रजाः सुरासुरनरा नागाः खगा मृगसरीसृपाः गन्धर्वाप्सरसो यक्षाः रक्षो भूतगणोरगाः पश्वः पितरः सिद्धा विद्यात्राश्चारणाद्रुमाः अन्ये च विविधा जीवाः जलस्थलनभौकसः ग्रहर्क्षकेतवस्तारास्तडितस्तनयित्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्च यत् तेनेदमावृतं विश्वं वितस्तिमधितिष्ठति स्वधिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपं स्तपत्यन्तर्बहिः पुमान् सोमृतस्याभयशेषो मर्त्यमन्नं यदत्यगात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसस्थितिपदो विदुः अमृतं क्षेममभयं त्रिमूर्ध्नोधायि मूर्धसु पादास्त्रयो बहिश्चासन् अप्रजानां य आश्रमाः अन्तस्त्रिलोक्यास्त्वपरो गृहमेधो बृहत्वतः श्रुतिविचक्रमे विश्वं शासनानशने उभे यद्विद्या च विद्या च पुरुषस्तु भयाश्रयः यस्मादण्डं विराजज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यमत्यगात् विश्वं गोपीः सूर्य इवातपन् यदास्य नाभ्यान्नलिनात् अहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवादृते
तेषु यज्ञस्य पशवः सवनस्पतयः कुशाः इदं चेदेव यजनं कालश्चोरुगुणान्वितः वस्तून् योषधयः स्नेहा रसलोहमृदो जलं रुचो यजुंसि सामानि चातुर्होत्रं च सत्तम नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः सङ्कल्पस्तन्त्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणं पुरुषावयवैरेते सम्भारा सम्भृता मया इति सम्भृतसम्भारः पुरुषावयवैरहम् तमेव पुरुषं यज्ञं तेनैवायजमीश्वरं ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयो परे पितरो विबुधा दैत्या मनुष्या क्रतुभिर्विभुम् नारायणे भगवती तदितं विश्वमाहितं गृहीतमायोरुगुणसर्गादावगुणस्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिदृक् इति ते विहितं तात यतेदमनुपृच्छसि नान्यद्भगवतः किञ्चित् भाव्यं सदसदात्मकं न भारतीमेऽङ्गमृषोपलक्ष्यते न वै क्वचिन्मे मनसो मृषा गतिः न मे हृषीकानि पतन्त्यसत्पथे यन्मे हृदौत्कण्ठ्यवता धृतो हरिः सोऽहं समाम्नायमयस्तपोमयः प्रजापतीनाम् अभिवन्दितः पतिः आस्थाय योगं निपुणं समाहितस्तं नाद्य गच्छं यत आत्मसम्भवः नतोऽस्म्यहं तच्चरणं समीयुषां भवच्चिदं स्वस्त्ययनं सुमङ्गलं यो ह्यात्ममाया विभवं स्म पर्यगात् यथा नभस्वान्तमता परे कुतः नाहं न यूयं यदृतां गतिं विदुर्न वामदेवः किमुता परे सुराः तन्मायया मोहितबुद्धयस्त्विदं विनिर्मितं चात्मसमं विचक्ष्महे यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यः पुरुषः कल्पे कल्पे सृजत्यजः आत्मात्मन्यात्मनात्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक्सम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयं ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशयाः यदा तदेवासत्तर्कैस्तिरोधीयेत विप्लुतम् आद्योऽवतारः पुरुषः परस्य कालस्वभावः सदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् स्तास्नु चरिष्णु धूम्नः अहं भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवदादयश्च स्वर्लोकपालाः खगलोकपालाः लोकपालास्तललोकपालाः गन्धर्वविद्याधरचारणेशाः ये यक्षरक्षोरगणागनाथाः ये वा ऋषीणां ऋषभाः पितॄणां दैत्येन्द्रसिद्धेश्वरदानवेन्द्राः अन्ये च ये प्रेतपिशाचभूत कूष्माण्डयादो मृगपक्ष्यधीशाः यत्किं च लोके भगवन्महस्वदोजःसहस्वत्पलवत् क्षमावत् श्रीह्रीविभूत्यामवदद्भूतार्णं
तत्त्वं परं रूपवदस्वरूपं प्राधान्यतो यान् ऋष आमनन्ति लीलावतारान् पुरुषस्य भुम्नः आपीयतां कर्णकषायशोषान् अनुक्रमिष्येत इमान् सुपेशान्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे षष्ठोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।